अपराध क्षमापण स्तोत्रम्। ॐ अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुरा सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानादिस्मृते भ्रान्त्या यन्यूकमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्मातः सच्चिदानंद विग्रहे ग्रहाणार्चार्मि मां प्रीत्या प्रसीद परमेश्वरी सर्वरूपमयी देवी सर्वदेवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीं। यत्क्षरं परिभ्रष्टं मात्राहीनश्च यद्यवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादान् महेश्वरी। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दिक्षरहीनमरीतं तदस्तु सम्पूर्णतं प्रसादतः संकल्पसिद्धिश्च सदैव जायताम्। प्रसीद भगवत्यम्ब प्रसीद भक्तवत्सले प्रसादं कुरु मे देवी दुर्गे देवी नमोऽस्तु ते। ॐ अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुरा सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानादिस्मृते भ्रान्त्या यन्यूकमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्मातः सच्चिदानंद विग्रहे ग्रहाणार्चार्मि मां प्रीत्या प्रसीद परमेश्वरी सर्वरूपमयी देवी सर्वदेवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीं। यत्क्षरं परिभ्रष्टं मात्राहीनश्च यद्यवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादान् महेश्वरी। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दिक्षरहीनमरीतं तदस्तु सम्पूर्णतं प्रसादतः संकल्पसिद्धिश्च सदैव जायताम्। प्रसीद भगवत्यम्ब प्रसीद भक्तवत्सले प्रसादं कुरु मे देवी दुर्गे देवी नमोऽस्तु ते। ॐ अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुरा सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानादिस्मृते भ्रान्त्या यन्यूकमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्मातः सच्चिदानंद विग्रहे ग्रहाणार्चार्मि मां प्रीत्या प्रसीद परमेश्वरी सर्वरूपमयी देवी सर्वदेवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीं। यत्क्षरं परिभ्रष्टं मात्राहीनश्च यद्यवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादान् महेश्वरी। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दिक्षरहीनमरीतं तदस्तु सम्पूर्णतं प्रसादतः संकल्पसिद्धिश्च सदैव जायताम्। प्रसीद भगवत्यम्ब प्रसीद भक्तवत्सले प्रसादं कुरु मे देवी दुर्गे देवी नमोऽस्तु ते। ॐ अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुरा सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानादिस्मृते भ्रान्त्या यन्यूकमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्मातः सच्चिदानंद विग्रहे ग्रहाणार्चार्मि मां प्रीत्या प्रसीद परमेश्वरी सर्वरूपमयी देवी सर्वदेवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीं। यत्क्षरं परिभ्रष्टं मात्राहीनश्च यद्यवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादान् महेश्वरी। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दिक्षरहीनमरीतं तदस्तु सम्पूर्णतं प्रसादतः संकल्पसिद्धिश्च सदैव जायताम्। प्रसीद भगवत्यम्ब प्रसीद भक्तवत्सले प्रसादं कुरु मे देवी दुर्गे देवी नमोस्तुते। ॐ अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुरा सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानादिस्मृते भ्रान्त्या यन्यूकमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे ग्रहाणार्चार्मि मां प्रीत्या प्रसीद परमेश्वरी सर्वरूपमयी देवी सर्वदेवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीं। यत्क्षरं परिभ्रष्टं मात्राहीनश्च यद्यवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादान् महेश्वरी। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दिक्षरहीनमरीतं तदस्तु सम्पूर्णतं प्रसादतः सङ्कल्पसिद्धिश्च सदैव जायताम्। प्रसीद भगवत्यम्ब प्रसीद भक्तवत्सले प्रसादं कुरु मे देवी दुर्गे देवी नमोस्तुते। ॐ अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुरा सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानादिस्मृते भ्रान्त्या यन्यूकमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे ग्रहाणार्चार्मि मां प्रीत्या प्रसीद परमेश्वरी सर्वरूपमयी देवी सर्वदेवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीं। यत्क्षरं परिभ्रष्टं मात्राहीनश्च यद्यवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादान् महेश्वरी। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दिक्षरहीनमरीतं तदस्तु सम्पूर्णतं प्रसादतः सङ्कल्पसिद्धिश्च सदैव जायताम्। प्रसीद भगवत्यम्ब प्रसीद भक्तवत्सले प्रसादं कुरु मे देवी दुर्गे देवी नमोस्तुते। ॐ अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुरा सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानादिस्मृते भ्रान्त्या यन्यूकमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे ग्रहाणार्चार्मि मां प्रीत्या प्रसीद परमेश्वरी सर्वरूपमयी देवी सर्वदेवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीं। यत्क्षरं परिभ्रष्टं मात्राहीनश्च यद्यवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादान् महेश्वरी। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दिक्षरहीनमरीतं तदस्तु सम्पूर्णतं प्रसादतः सङ्कल्पसिद्धिश्च सदैव जायताम्। प्रसीद भगवत्यम्ब प्रसीद भक्तवत्सले प्रसादं कुरु मे देवी दुर्गे देवी नमोस्तुते। ॐ अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुरा सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानादिस्मृते भ्रान्त्या यन्यूकमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे ग्रहाणार्चार्मि मां प्रीत्या प्रसीद परमेश्वरी सर्वरूपमयी देवी सर्वदेवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीं। यत्क्षरं परिभ्रष्टं मात्राहीनश्च यद्यवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादान् महेश्वरी। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दिक्षरहीनमरीतं तदस्तु सम्पूर्णतं प्रसादतः। सङ्कल्पसिद्धिश्च सदैव जायताम्। प्रसीद भगवत्यम्ब प्रसीद भक्तवत्सले प्रसादं कुरु मे देवी दुर्गे देवी नमोऽस्तु ते। ॐ अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुरा। सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानादिस्मृते भ्रान्त्या यन्यूकमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे ग्रहाणार्चार्मि मां प्रीत्या प्रसीद परमेश्वरी। सर्वरूपमयी देवी सर्वदेवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीम्। यत्क्षरं परिभ्रष्टं मात्राहीनश्च यद्यवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादान् महेश्वरी। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दिक्षरहीनमरीतं तदस्तु सम्पूर्णतं प्रसादतः सङ्कल्पसिद्धिश्च सदैव जायताम्। प्रसीद भगवत्यम्ब प्रसीद भक्तवत्सले प्रसादं कुरु मे देवी दुर्गे देवी नमोऽस्तु ते। ॐ अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुरा। सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानादिस्मृते भ्रान्त्या यन्यूकमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे ग्रहाणार्चार्मि मां प्रीत्या प्रसीद परमेश्वरी। सर्वरूपमयी देवी सर्वदेवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीम्। यत्क्षरं परिभ्रष्टं मात्राहीनश्च यद्यवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादान् महेश्वरी। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दिक्षरहीनमरीतं तदस्तु सम्पूर्णतं प्रसादतः सङ्कल्पसिद्धिश्च सदैव जायताम्। प्रसीद भगवत्यम्ब प्रसीद भक्तवत्सले प्रसादं कुरु मे देवी दुर्गे देवी नमोऽस्तु ते। ॐ अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुरा। सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानादिस्मृते भ्रान्त्या यन्यूकमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे ग्रहाणार्चार्मि मां प्रीत्या प्रसीद परमेश्वरी। सर्वरूपमयी देवी सर्वदेवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीम्। यत्क्षरं परिभ्रष्टं मात्राहीनश्च यद्यवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादान् महेश्वरी। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दिक्षरहीनमरीतं तदस्तु सम्पूर्णतं प्रसादतः सङ्कल्पसिद्धिश्च सदैव जायताम्। प्रसीद भगवत्यम्ब प्रसीद भक्तवत्सले प्रसादं कुरु मे देवी दुर्गे देवी नमोऽस्तु ते। इति श्री अपराध क्षमापण स्तोत्रं सम्पूर्णम्।